क्षः सहस्रवादः शवोमग्गं सर्वतस्कृत्वा ततश्चद्दशाङ्गुलं पुरुष एवेदगं सर्वं जतभूतं यच्छभाव्यं उत मृततवस्य सान अजजन्नेनादिराहतिः एतावानस्य महिमदार्ज्याय आश्यवारगः पादोसे हववत् पुनः ततो व्यक्वं व्यक्रामस्साधनानधने अभिः तदुविराडजाय तद्विराजो अविवारगः ददातो अत्यरत्यरवस्साद्धो विमथो पुरः तस्माज्जतिना सर्वहुतरिजः सामानिजद्दिरे छान्दागं सुजद्दिरे तस्मादजायतः तस्मादस्माजायन्त च केजो भयाजतः गावो हजद्दिरे तस्मादस्मजादायावयः तां जतनां बर्हेगपरोक्षं बर्हं जातमक्रतः स्तेन देव अजयन्दधाद्यारिकयश्च ते जत्पोरखं यदतः प्रतिधाव्यकल्पयन्नः मुखं किमस्यास्येत्यं बाहो किमोरुपाद उच्चैतिः ब्राह्मणस्य मुखमासिबाहो राजन्यः कृतः ओरो ततस्य तद्भयस्यः पतिभाङ्गुशोऽद्रो अजायतः चान्द्रमा मनसो जातदक्षोः शोर्जो अजायतः सोत्राद्वाडस्य वराडस्य मुखादग्निरजायतः नाभ्य आसिदान्तरिक्षगुंशस्नोर्जोः समवर्ततः पतिभ्यां भो मृत्युजः सोत्रा तदा लोका अकल्पयन्नः जत्पुरुषेण हविघादे भाजत्नपतनपदं वसन्तोऽस्यासे द्राज्यन्द्रेक्मद्वः सरद्ववः सप्तास्या संवरद्वयस्त्रः सप्तदमिदः कृताः देवाददद्दन्तान्वान अपद्दं वरघं वसम्मः जजनेन यज्ञमयदन्तदेवास्तानि दत्त्वा आणिप्रथमा आन्यासन्नः देहनागं महिमानः सदन्तप्रभोर्भेदाद्याः शान्तिरेवः अद्यः संवृतः प्रदेभ्यैरथा स विश्वकर्मणः समवर्तदाग्रे तस्य दष्टाभ्यपदब्रह्ममेतधनमर्तस्य देवमत्तमाजानवग्रे वेद हमेघं वरघं वहन्तमादित्यवर्णन्दमदः परस्तादः तमेव विदित्वा किमित्थमेति मान्यः पञ्चाविद्यते यनायः प्रजा परस्तरति गर्भे आन्तरजायमानः बहुधद्विजायते तस्य जानिं परिपश्यन्ति धीरतस्मिन् हतस्तुर्भवननवस्वः जो देवेभ्य आदपति जो देवानां पुरोहितः पार्पो जो देवेभ्यो जातो नभो रुधाय ब्राह्मणः रुजां ब्राह्मं जनयन्तदेव अग्रस्तवब्रवन्नः यस्त्वेवं ब्राह्मणो विद्यतस्य देव अजनमदः श्रेश्च ते लक्ष्मेश्च वदिनवहोरात्रे पार्श्वे नक्षत्राणि रोपवस्मिनो व्यादम्बः यस्तान्निघाणभों एघाण सर्वलोकं एघाणः हरिः ॐ नमो नमो भगवते भगवते विश्वेश्वराय त्राम्बकाय त्रिगुणात्रिकालाय कालात्रिकालाय नीलकण्ठाय महादेवाय नमो नमः।